अथ दलस्तोत्रम् अस्य श्रीदलस्य आदिनारायण ऋषिः श्री गायत्री छन्दः चण्डी कात्यायनी देवता ऊ ह्रीं अं कं घं गं घं चण्डी चण्डायुधे आं हृदयाय नमः ॐ ह्रीं ईं चं छं जं झं ञं जडाबद्धचन्द्रलेघे ईं शिरसे स्वाहा ॐ ह्रीं ॐ टं ढं डं ढं महाज्वलनशिखि ॐ शिखायै वषड् ॐ ह्रीं एं तं धं दं धं नं महासर्पयज्ञोपवीतिनी ऐं कवचाय हुं ऊ ह्रीं औं पं फं बं भं मं सोमसूर्याग्निनेत्रे नेत्रत्रयायवौषड् ॐ ह्रीं अं यं रं लं वं शं शं सं हम छम मातृका देवी चरा रक्ष रक्षरक्ष अस्त्राय फट अथ ध्यान अष्टौंगी महिष्य मर्नी सशंघचक्रांगुशूलधारिणी तां दिव्ययोगीं सहजातवेधसीं दुर्गां सदा शरणमहं प्रपद्ये ॐ नमो भगवती जय जय चामुण्डे चण्डी चण्डेश्वरी चण्डायुधे चण्डरूपधारिणी ताण्डवप्रिये कुण्डलीभूददिङ्नागमण्डलीभूतगण्ठस्थले समस्तजगदण्डसंहारकारिणी परे अनन्दानन्दरूपे शिवे नरशिरोमालालङ्कृतवक्षस्थले मणिमकुटचूडाबद्धार्थचन्द्रखण्डे महाभीषणे देवी परमेश्वरी महामाये षोडशकलापरिवृतोल्लासिते महादेवासुरसमरनिहतरुधिरार्द्रीकृतालम्बिततनु कमलोद्भासिताकाशे सम्पूर्णरुधिरशोभित महाकपालवक्त्रहासिनी दृढधरनिबध्यमानरोमराजीसहित हेमकाञ्जीदामुज्ज्वलितवसनारुणी भूतनूपुरप्रज्वलितमहीमण्डले महाशम्भुरूपे महाव्याघ्रचर्माम्बरधरे महासर्पयज्ञोपवीतिनी महाश्मशानभस्मोद्धूलितसर्वाङ्गगात्रे काळी काली महाकाळी कालाग्निरुद्रकाली कालसङ्घर्षिणि कालनाशिनी कालरात्रिसञ्चारिणि नभो भक्षिणि नानाभूतप्रेत्तपिशाजगणसहस्रसञ्चारिणि नानाव्याधिप्रशमनि सर्वदुःखशमनी सर्वदारिद्र्यनाशिनी धगेत्यास्वादिदमांसघण्डे गात्रविक्षेपकळकलायमानकङ्गालधारिणी मधुमांसरुधिरावसिक्तविलासिनी सकलसुरासुरगन्धर्व यक्षविद्याधर किन्नर स्तूयमानचरिते सर्वास्त्रमन्त्रतन्त्रभूताधिकारिणि सर्वशक्तिप्रधाने सकललोकपावनी सकललोकभयप्रक्षालिनी सकललोकैगजननि ब्रह्माणि माहेश्वरी कौमारी वैष्णवी शङ्घिनी वाराहीन्द्राणि चामुण्डा महालक्ष्मीरूपे महाविद्ये योगेश्वरी योगिनी चण्डिके महायोगिनी माये विश्वेशरूपिणी सर्वाभरणभूषिते अतलवितलसुतलरसातलतलातलमहातल पातालभूर्भुवः सुवर्महर्जनस्तपःसत्याख्यचतुर्दशभुवनैगनाथे महाक्रूरे प्रसन्नरूपधारिणी ॐ नमो पिता महाय ओ शिवायेदि सकललोकजप्यमानब्रह्मविष्णुमहेश्वररूपिणी दण्डकमण्डलुकुण्डलधारिणी सावित्री सर्वमङ्गलप्रदे सरस्वती पद्मालये पार्वती सकलजगत्स्वरूपिणी शङ्खचक्रगदा पद्मधारिणी परशुशूल पिनाकटङ्घारिणी शरजापशूलकरबाळ खड्गडमरुकाङ्गुशगदा परशुतोमरभिण्डिपाल भुसुण्डीमुद्गरमुसलपरिघायुध दोर्दण्डसहस्रे चन्द्रार्कवह्निनयनः सुन्दरी इन्द्राग्नियमनिरुधि वरुणवायुकुबेरे शानप्रधानशक्तिहेतुभूदे सप्तद्वीपसमुद्रोपरि महाव्याप्तेश्वरी महासचराचरप्रपञ्चमालालङ्कृतमेदिनी नाथे महाप्रभा महाकैलासपर्वद्यानवन विहारिणी नदीतीर्थदेवतायतनाल वसीष्ठवामदेवादिमहामुनिगणवंद्यमचरण महात्म्ये पर्याप्तवेदवेदाङ्गाद्यनेकशास्त्राद्याधारभूते शब्दब्रह्ममयि लिपिदेवि मातृका देवी, देवी। चिरं मां यक्ष रक्ष मम शत्रून् हुङ्गारेण ना नाशय नाशय भूतप्रेतपिशाजादीन् उच्चाडयो समस्तग्रहान् समस्तग्रहान्वशी गुरु वशीगुरु मोहय मोहय स्तम्भय स्तम्भय मोदय मोदय उन्मादयोन्मादय विध्वंसय विध्वंसय द्रावय द्रावय श्रावय श्रावय स्तोभय स्तोभया संक्रामय संक्राम सकलारातीन्मूर्धन स्फोट स्फोड़ मम शत्रूं शीघ्र मारय मरया जाग्रस्वस सुषुवस्था अस्म राजोराग्निजलवाद विषभूत शुमुरादि नानारोगेभ्यो नानाभिचारेभ्यो नानापवादेभ्यः परकर्ममन्त्रतन्त्रयन्त्रौषधशल्यशून्यक्षुद्रेभ्यः सम्यं मां रक्ष रक्ष ॐ श्रीं ह्रीं क्ष्मौ मम सर्वशत्रुप्राणसंहारकारिणी हुं फट् स्वाहा इति दडस्तोत्रम्